ನಮಸ್ಕಾರ ಭಕ್ತರೇ, ಇಂದು ಮಾಘ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ. ಈ ದಿನವು ಗಣೇಶ ದೇವರು ಮನುಕುಲಕ್ಕೆ ಕೊಟ್ಟ ವರದಾನ. ಏಕೆಂದರೆ ಇಂದು ನಾವು ಗಾರ್ಗ್ಯ ಮುನಿಗಳು ಹೇಳಿದ ಈ ಮಂತ್ರವನ್ನು ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ನಾನಾ ವಿಧದ ಪಾಪಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ, ಮಹಾ ಉಗ್ರ ಪಾಪಗಳು ಕೂಡ ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಸಂಕಷ್ಟದಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ. ಇಂದು ಗಣೇಶ ದೇವರಿಗೆ ಅಭಿಷೇಕ ಮಾಡಿ ಆ ಜಲವನ್ನು ತಲೆಗೆ ಹಾಗೂ ಹಣೆಗೆ ಹಚ್ಚಿ. ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಅತ್ಯಂತ ಶುಭ ಫಲ ಸಿಗುತ್ತದೆ. ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ. ಯಾರು ಮುಕ್ತನು ಎಂದು ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಹೇಳುತ್ತಿದ್ದಾರೆ. ಶ್ಲೋಕವು ಹೀಗಿದೆ: ಯತೇಂದ್ರಿಯ ಮನೋಬುದ್ಧಿ ಮುನಿರ್ಮೋಕ್ಷ ಪರಾಯಣ ವಿಗತೇಚ್ಛಾ ಭಯ ಕ್ರೋಧೋ ಯಹ ಸದಾ ಮುಕ್ತ ಏವ ಸಹ. ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ: ನಿಗ್ರಹಿಸಿದ ಇಂದ್ರಿಯ ಮನಸ್ಸು ಬುದ್ಧಿಗಳುಳ್ಳವನು, ಇಚ್ಛೆ ಭಯ ಕ್ರೋಧಗಳಿಂದ ರಹಿತನು, ಮೋಕ್ಷಪರಾಯಣನೂ ಮುನಿಯೂ ಆದವನೇ ಯಾವಾಗಲೂ ಮುಕ್ತನಾಗಿರುವನು ಎಂದು. ಭಕ್ತರೇ, ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ನನ್ನದೊಂದು ವಿನಂತಿ. ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ. ಮಂತ್ರ ಕೇಳುವಾಗ ಓಂ ಗಣೇಶಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಭಕ್ತರೇ, ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿ. ಬಾಹ್ಯಂ ನಾನಾವಿಧಂ ಪಾಪಂ ಮಹೋಗ್ರಂ ತಲ್ಲಯಂ ವೃಜೇತ್. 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 ಬಾಹ್ಯಂ ನಾನಾವಿಧಂ ಪಾಪಂ. महोग्रं तल्लयं व्रजेत्। बाह्यं नानाविधं पापं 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 महोग्रं तल्लयं व्रजेत्। बाह्यं नानाविधं पापं। महोग्रं तल्लयं व्रजेत्। बाह्यं नानाविधं पापं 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 महोग्रं तल्लयं व्रजेत्।